रत्नैः कल्पितमासनं हिमजलैः स्नानं च दिव्याम्बरं नानारत्नविभूषितं मृगमदा मोदाङ्कितं चन्दनं जातीचम्पकबिल्वपत्र पुष्पं च धूपं तथा दीपं देवदयानिधे पशुपते हृत्कल्पितं गृहताम् संवर्णे नवरत्नखण्डरचिते पात्रे घृतं पायसम् भक्ष्यं पञ्चविधम् पयोदधियुतं रम्भाफलम् पानकम् शाकानामयुतञ्जलं रुचिकरं कर्पूरखण्डोज्ज्वलम् ताम्बूलं मनसा मया विरचितं भक्त्या प्रभो स्वीकुरु छत्रञ्चामरयोर्युगं चादर्शकं निर्मलं वीणाभेरिमृदङ्गकाहलकला गीतं च नृत्यं तथा साष्टाङ्गं प्रणतिस्तुतिर्बहुविधा ह्येतत्समस्तं मया सङ्कल्पेन समर्पितन्तव विभो पूजाङ्गृहाण प्रभो आत्मा त्वं गिरिजामतिः सहचराः प्राणा शरीरं गृहम् पूजा ते विषयोपभोगरचना निद्रासमाधिस्थितिः सञ्चारः पदयोः प्रदक्षिणविधिस्तोत्राणि सर्वागिरो यद्यत् कर्म करोमि तद्द दखिलम शंभोतव आराधनां कर चरण वा कायजं कर्मजं वा श्रवण नयनजं वा मानसं वा अपराधं विहितम विहितं वा सर्वमे तत्क्षमस्व जय जय करुणाब्धे श्री महादेव शंभो श्रीमच्छङ्कराचार्यविरचितं श्रीशिवमानस्पूजा समाप्तम्